जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। 21तमः श्लोकः। त्रिविधं नरकस्य एतत् द्वारं नाशनम् आत्मनः कामक्रोधः तथा लोभः तस्मात् एतत् त्रयं त्यज। ओम। गीताचार्यः श्रीकृष्ण परमात्मा अर्जुन समेतम् अस्मान् सर्वान् दैवासुरसम्पद्विभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, आसुरस्वभाविनः आत्मसाक्षात्कारं प्राप्तुं न शक्नुवन्ति। आत्मसाक्षात्कारम् अप्राप्तिः आत्मनाशः भवति। अस्य नरकस्य त्रिविधमुख्यद्वाराणि भवन्ति, कामः, क्रोधः, लोभः च। अतः एतानि परित्यजेत् अर्जुन। एवं श्रीकृष्ण परमात्मा अस्मान् सर्वान् कामः, क्रोधः, लोभः इति त्रिविधद्वाराणि यानि आत्मनाशाय नयन्ति तानि अपाकर्तुं सूचयति। अतः वयं सर्वे काम, क्रोध, लोभान् अस्माकं स्वभावे न स्वीकुर्मः, येन आत्मनाशः भवति। कामः एकः मानसिकविकारः अस्ति, येन वयं पीडां, हानिं वा अनुभवामः। अतः वयम् अस्मासु कामम् अपाकर्तुं प्रयत्नं कुर्मः। क्रोधः एका मानसिक अवस्था भवति, येन मनश्शान्तिः न भवति। यावत् वयं क्रोधं निवारयितुं, दूरीकर्तुं च प्रयत्नं न कुर्मः, तावत् एतस्य क्रोधस्य कारणेन पीडां, हानिं च अनुभवामः एव। अतः क्रोधम् अपाकर्तुं प्रयत्नं कुर्मः। लोभः अपि एका मानसिक अवस्था भवति, येन वयम् अर्जितं धनं भोक्तुं न शक्नुमः। दीनानाम्, अभाविनां कृते दानं न कुर्मः। आवश्यकानि वस्तूनि अपि न क्रीणीमः। एवंविध लोभं न वर्धयितुं सावधानाः भवामः। काम, क्रोध तथा लोभः अस्मासु भवन्ति चेत् अस्माकं जीवनं नष्टाः भविष्यति इति श्रीकृष्णपरमात्मनः सूचनां स्मरन्तः एते अस्माकं व्यक्तित्वे न भवेयुः इति सावधानाः भवामः। श्रीमन्नारायणप्राप्तिः एव अस्माकं जीवलक्ष्यम् इति मत्वा श्रीमन्नारायणे एव शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। त्रिविधं नरकस्यैतत् द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मात् एतत्त्रयं त्यज। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति।
श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा तपः यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। त्रिविधं नरकस्य एतत् द्वारं नाशनम् आत्मनः कामक्रोधः तथा लोभः तस्मात् एतत् त्रयं त्यज। ॐ त्रिविधं नरकस्यैतत् द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मात् एतत् त्रयं त्यज।